सूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः तार्क्ष्योऽध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यरिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः जीवपालश्च शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भः परो हरिः सर्वदेवा प्रियंकरः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगन्धोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः शोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो वायुमूर्तिश्च ब्रह्ममूर्तिर्जलस्थितः ब्रह्म विष्णु दृष्टिपालः परमो व्रतदायकः धनी च धनदाता च धनगर्भो महेश्वरः पाशपाणिः सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिः सुराचार्यो जगद्व्यापी जितेन्द्रियः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा
सिन्धुर्कृपाळुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बालवृद्धस्तनूरूपो विश्वकर्मा बडो बडः अनेकमूर्तिः सततं सत्यवादी सतङ्गतिः लोकब्रह्म बृहद्ब्रह्म स्थूलब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः दुर्गपालः क्षेत्रनाथो रतिशो रतिनायकः बलि विश्व बलाचारी बलदो बलि वामनः दरः सहस्रचन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमापाश्च स्वाहाकारः स्वधाकारः मत्स्यः कूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामालधारी च जातिज्योतिप्रियः सदा बृहत्पीता महापीता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बडो राज्ञं माङ्गल्यं सर्वमङ्गलः सर्वबालो देहधारी राज्ञश्च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावनविहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवस्य भुवनो भवपालकः तत्त्वं रजस्तमो धीरहङ्कार परोपिता आकाशङ्गः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च कृपालुः देहधारकः सहस्रशीर्षास्त्री विष्णुर्नित्यो जिष्णुर्निरलयः हर्ता च धाता च सत्यदिख्यादिपालकः कमलाक्षः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपारिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्वदेवरूपो नमस्कृत्यः निगमागमचारी च कृष्णगम्या स्वयं जसाः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यः परोजमाः भूतवासी परोक्षश्च सर्ववासी चराश्रयः कन्दर्परक्षकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्तपः मथुरापुरवासी च द्वारिको द्वारिकापतिः मथुरापुरवासी च द्वारिको द्वारिकापतिः वसन्तऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्याम घनाघना समद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् चतुर्मूर्तिश्चतुर्बाहुश्चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्र
पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः। चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परोहरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः। अम्बुपाणिः चक्रपाणिः पद्मनाभो नरोत्तमः जगतां पालको व्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजः शक्रभूपश्च भूपतिः नीलाद्रिपतिनाथश्च अनन्तः पुरुषोत्तमः। तार्क्ष्योऽभ्यां